श्रीमन्नारायणीयम् अथ अष्टमस्कन्धः सप्तविंशदशकम् क्षीराब्धिमथनम् कूर्मावतारवर्णनम् दुर्वासासुरवनिताप्त दिव्यमाल्यम् शक्राय स्वयमुपदाय तत्र भूयः नागेन्द्र प्रतिमुदिते शशापशक्रम् काक्षान्तिस्त्वदितर देवतांशजानाम् शापेन प्रतितजरेत निर्जरेन्द्रे देवेष्वप्यसुरजितेषु निष्प्रभेषु शर्वाद्या कमलजमेत्य सर्वदेवा निर्वाणप्रभवसमं भवन्तमापुः ब्रह्माद्यैः स्तुतमहिमाचिरं तदानीं प्रादुष्यन् वरदपुरः परेण धाम्ना हे देवा दितिजकुलैर्विधाय सन्धिं पीयूषं परिमथतेति पर्यसास्त्वम् सन्धानं कृतवती दानवै सुरौघे मन्थानं नयति मदेन मन्दराद्रिं भ्रष्टेऽस्मिन् पदरमिवोद्वहन् खगेन्द्रे सद्यस्त्वं विनिहितवान् पयोधौ आधाय द्रुतमथ वासुकिं वरत्रां पादोदौ विनिहित सर्वबीजजाले प्रारब्धे मदनविदौ सुरासुरैस्तैः व्याजात्वं भुजगमुखे करोऽसुरारीन् क्षुब्धाद्रौ क्षुभितजलोदरे तदानीं दुग्धाब्धौ गुरुतरभारतो निमग्ने देवेषु व्यदिततमेषु तत्प्रियैषीः प्राणैषी कमटतनुं कठोरपृष्ठां श्रीकृष्णशरणं मम सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द वज्रातिस्थिरतरकर्परेण विष्णु विस्तारात् परिगतलक्षयोजनेन अम्बोधे कुहरगतेन वश्मणात्वं निर्मग्नं क्षितिधरनाथमुन्निनेत उन्मग्ने झटिति तदा धराधरेन्द्रे निर्मेधुर्दृढमिह सम्मदेन सर्वे आविश्य द्वितयगणेऽपि सर्पराजे वैवश्यं परिशमयन्न विवृधस्तान् उत्थाम भ्रमणजवोन्न मद्गिरीन्द्र न्यस्तैकस्थिरतरहस्तपङ्कजं त्वाम् अभ्रान्ते वीथिगिरिशादय प्रमोदात् उद्भ्रान्ता नुनुरुपात्तपुष्पवर्षा दैत्यौघे भुजगमुखानिलेन तप्ते तेनैव त्रिदशकुलेऽपि किञ्चिदार्ते कारुण्यात् तव किल देव वारिवाह प्रावर्षन् अमरगणान्न दैत्य संघान् उद्भ्राम्य बहुतिमि नक्रचक्रवाले तत्राब्धौ चिरमथितेऽपि निर्विकारे एकस्त्वं करयुगकृष्ण सर्पराज सन्राजन्
पवनपुरेश पाहि रोगात्। श्रीकृष्ण शरणं मम। सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द।